श्री राम। व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकस्य डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः चलति। अद्य निष्ठा च व्यजनात् आश्रितः कर्ता रिक्ते विभाषा वेणिन्धानयोः उपोत्तमं रीति अन्तोवत्याः ईवत्याः एतेषां सूत्राणां व्याख्यानं जायमानं विद्यते। पूर्वं सूत्रमस्ति निष्ठा च व्यजनात्। निष्ठा च व्यजनात् इति सूत्रस्य व्याख्यानं करोति काशिकाकारः। निष्ठान्तं च द्व्यच संज्ञायां विषये आद्युदात्तं भवति, सचेत आदिः अकारो न भवति। अत्र सूत्रमिदम् एवं भूतं शब्दम् आद्युदात्तं विधाति यच्च निष्ठान्तं पदं द्व्यच स्यात् स च संज्ञा विषयकः स्यात्, अर्थात् संज्ञा विषये सः शब्दः प्रवृत्तः स्यात्। अपि च तस्य शब्दस्य यः आदिः सः आकारः स न भवेत्, अर्थात् ह्रस्वकारः स्यात् दीर्घाकारः न स्यात्। तदा सः शब्दः आद्युदात्तः भवति अनेन सूत्रेण। यथा अत्र डुदाय दाने धातोः यदक्ता प्रत्ययः भवति, अत्र दद् इति आदेशे दत्तः इति रूपं जायते। एवमेव गुपु रक्षणे धातोक्ता प्रत्ययकृते सति गुप्तः इति रूपं जायते। बुध आगमने धातोक्ता प्रत्ययकृते सति बुद्धः इति रूपं जायते। दत्तः गुप्तः बुद्धः एते सर्वेपि शब्दाः संज्ञायां प्रयुज्यन्ते। फलतः अत्र एते शब्दाः द्व्यच अपि वर्तन्ते। फलतः एतेषाम् आदिः अर्थात् दत्तः इत्यत्र द घटकः अकारः, गुप्तः इत्यत्र गु घटकः उकारः, बुद्धः इत्यत्र गु घटकः उकारः, एते उदात्तः भवन्ति। चेदिदं सूत्रं न स्यात् तर्हि अत्र कः स्वरः उदात्तः स्यात् इति जिज्ञासायाम् अत्र काशिकाकारः वदति प्रत्ययस्वरापवादः। अत्र सतिशिष्टस्वरत्वेन प्रत्ययस्वरः भवति, ता घटकः अकारः स च उदात्तः वर्तते। तेन एतत्सूत्रं चेत् न स्यात् तदा एते शब्दाः अन्तोदात्ताः स्युः प्रत्ययस्वरेण। अपि च चेत् एते शब्दाः संज्ञायां न स्युः तथापि एते अन्तोदात्ताः स्युः इति कथनस्य आशयः। यथा निष्ठेति किम्, अर्थात् निष्ठा प्रत्ययान्तः स शब्दः भवेत् संज्ञायां रूढः। एवं भूतः शब्दः सः तत्र अद्युदात्तः भवति अनेन सूत्रेण। किन्तु यदा सः शब्दः निष्ठान्तः न भवति चेत् तर्हि सः उदात्तः न भवति। यथा देवशब्दः भीमशब्दः, देवशब्दोऽपि संज्ञावाचकः देवानां वाचकः भवति। एवं भीमशब्दोऽपि भीमस्य वाचकः वर्तते। भीमः पाण्डवः, तत्र पाण्डवेषु द्वितीयः इति कृत्वा अतएव मध्यमः। तो स च अत्र सम्प्राप्तः वर्तते। निष्ठान्तः नास्ति इति कृत्वा
एते सर्वेपि शब्दाः अन्तोदात्तः भवन्ति, अद्युदात्तः न भवन्ति। द्व्यचिति किं? चिन्तितः। चिन्तिति सचिति संज्ञाने धातुः ता प्रत्यये कृते सति चिन्तितः इति रूपं भवति। यद्यपि अयं शब्दः निष्ठान्तः वर्तते अथ च संज्ञायामपि वर्तते, तथापि द्व्यच नास्ति, बहुवच वर्तते। तस्मात् हेतोः एतस्य अन्तः उदात्तः भवति, अद्युदात्तः न भवति। एवमेव रक्षितः इत्यत्रापि बोध्यम्। अनादिः इति किम्? अर्थात् आदौ तत्र दीर्घाकारः न स्यात्। यदा त्रातः इत्यत्र आप्तः इत्यत्र त्रातः आप्तः इति संज्ञायां वर्तन्ते, किन्तु एतेषाम् आदिः आकारः वर्तते इति कृत्वा अत्र अद्युदात्तः न भवति, फलतः अन्तोदात्तता जायते। संज्ञायाम् इति किं? कृतं हृतम्, एते द्वच अपि द्वच तत्र द्वचः अपि सन्ति, अच्छ निष्ठान्ताः अपि सन्ति, किन्तु एते सर्वे संज्ञायां न वर्तन्ते इति कृत्वा अत्र न भवति। एवम् एतस्य सूत्रस्य व्याख्यानं काशिका ग्रन्थे विहितं वर्तते। पश्यामस्तावत् वयं भाष्यग्रन्थं भाष्यकारः एतद्विषये किं कथयति। निष्ठा च द्व्यजनात् इति सूत्रविषये अत्र वार्तिककारः वार्तिकं प्रस्तौति। निष्ठायां यञ् दीर्घत्वे प्रतिषेधः, निष्ठायां यञ् दीर्घत्वे प्रतिषेधो वक्तव्यः। अर्थात ययादौ प्रत्यय परे अत्र यः अजन्त यः अकारः यथा अच वर्तते तस्य प्रतिषेधः अत्र वक्तव्यः। यथा अत्र दत्ताभ्यां गुप्ताभ्यां, तो दत्त अत्र भ्यामादि परे सुपिच इति सूत्रेण अत्र दीर्घस्य प्रतिषेधः कथनीयः, दत्ताभ्यां गुप्ताभ्याम् इति। अत्र अनाकारान्ताः या निष्ठा इत्याश्रित्य अत्र वार्तिकारम्भः। अतः अत्र निष्ठायां यञ् दीर्घत्वे अत्र प्रतिषेधः स्यात्। अत्र तु स्यादेव इति धिया अत्र प्रश्नः। अत्र अनाकारान्त अत्र अनात् इत्यस्य अनकारान्तात् इति मत्वा अयं प्रश्नः वर्तते निष्ठायां यञ् दीर्घत्व प्रतिषेधः। यतो हि दत्ताभ्यां गुप्ताभ्याम् इत्यत्र ताघटकः आकारः दीर्घः भवति, तेन दीर्घस्य तस्य सत्वात् अत्र आकारान्तत्वं जायते। यतो हि यत् निष्ठा च द्व्यच अनात्, अनात् इत्यर्थः तत्र अनकारान्तात् इत्यर्थः। इति तात्पर्यं बुद्ध्वा अयं प्रश्नः कात्यायनेन उपस्थापितः। तदा एतस्य विषये अपरं वार्तिकम् अत्र उक्तम् अस्ति। न वा बहिरङ्गलक्षणत्वात्। किं कारणं बहिरङ्गलक्षणत्वात्? बहिरङ्गः अत्र दीर्घः, अन्तरङ्गः स्वरः, असिद्धं बहिरङ्गम् अन्तरङ्गे। अत्र यः दीर्घातो दीर्घो सुपिच इति सूत्रेण भवति सः बहिरङ्गः। अत्र निष्ठाद्व्यजनाति सूत्रेण यः अद्युदात्तस्वरस्य प्राप्तिः सः अन्तरङ्गः। अतः अत्र स्वरे कर्तव्ये बहिरङ्गः दीर्घः, असिद्धः अत्र स्यात्, असिद्धं बहिरङ्गम् अन्तरङ्गे। तदा उच्यते अत्र एतस्य परिभाषायाः आवश्यकता एव नास्ति। अन्तरङ्गेण प्रतिषेधम् अन्तरेण चैतां परिभाषां सिद्धम्, अर्थात् प्रतिषेधं विनैव एतां परिभाषां विनैव इत्यसिद्धं भवति। कथं सिद्धं भवति? कथं? नैवं विज्ञायते चेत् अकारान्ता निष्ठा। तत्र चेत् अकारान्ता निष्ठा इति वयं न विज्ञापयामः। किं तर्हि विज्ञापयामः? न चेत् आकारात् परा निष्ठा, आकारात् परा निष्ठा न स्यात्। तदा उच्यते अनात् या निष्ठा, अर्थात् अनकारात् परा या निष्ठा, तथा भूतः निष्ठान्तं यत् भूतं निष्ठान्तं यत् पदं तस्य आदिः उदात्तः भवति इति सूत्रस्य तात्पर्यम्। तर्हि अत्र दत्ताभ्यां गुप्ताभ्याम् इत्यत्रापि या निष्ठा सा अनात्परैव, अतः तत्र न कश्चन दोषः, न च प्रतिषेधस्य कस्यचित् आवश्यकता वर्तते, न च एतस्याः परिभाषा आवश्यकता वर्तते तस्य निषेधाय।
तदा उच्यते अत्र यद्येवं निर्देशश्चैव नोपपद्यते न ह्येषा आकारात् परा पंचमीर्युक्ता अर्थात तत्र अनात् इति यः निर्देशः स न भवितुमर्हेत् न ह्येषा आकारात् परा पंचमीयुक्ता आकारात् परा अत्र पंचमी उचिता नास्ति कथम् इह च प्राप्नोति आप्तः राद्धा इत्यत्र आप्तः राद्धा इत्यत्र प्राप्नोति कथमत्र प्राप्नोति अत्र आप्तः इत्यत्र राद्धा इत्यत्र किमस्ति अत्र आकारात् परा निष्ठा नास्ति कथम् आकारात् परा निष्ठा नास्ति आप्तः इत्यत्र राद्धा इत्यत्र तत्रोच्यते अत्र आकाराव्यवहित परत्वं निष्ठायाः तत्र आवश्यकं भवति अत्र आकारात् परं निष्ठा नास्ति कथमिति मध्ये पकारे व्यवधानात् एवं राद्धा इत्यत्र मध्ये धकार व्यवधानात् फलतः अत्र आद्युदात्तता न भवितुमर्हेत् इति अयं दोषः आयाति तदा उच्यते एवं तर्हि न चेत् अवर्णात् परा निष्ठा इति कथयामः यदा अवर्णात् परा निष्ठा न भवेत् तदा उच्यते भवेन्निर्देशः उत्पन्नः इह तु प्राप्नोति आप्तः राद्धा इत्यत्र इह च न प्राप्नोति यतः रतः इत्यत्र यदा एवं भूतः निर्देशः भवद्भिः क्रियते तदा आप्तः राद्धा इत्यत्र तु स्यात् किन्तु यतः रतः यम धातोः ता प्रत्यये सति यतः इति भवति एवं तत्र रम धातोः तत्र धातोः अत्र ता प्रत्यये कृते सति अत्र रतः इति भवति तो अत्र कथं प्राप्नुयात् अत्र तु न स्यात् यतोहि अकारात् परा अत्र निष्ठा वर्तते तदा उच्यते एवं तर्हि विहित विशेषणम् अकारान्तग्रहणं विहित विशेषणम् अकारान्तग्रहणं न चेदम् अकारान्तात् विहिता निष्ठा वर्तते अपितु अकारान्तात् विहिता निष्ठा इति तत्र न दोषः तो एवमपि दत्तः अत्र न प्राप्नोति यतोहि दत्तः इत्यत्र आकारात् परा निष्ठा तत्र विहिता भवति दा इति धातोः निष्ठा प्रत्ययः धा इति धातोः निष्ठा प्रत्ययः तो अत्र आकारात् परा निष्ठा भवति अतः अत्र न स्यात् इह च प्राप्नुयात् आप्तः राद्धा इत्यत्र तदा उच्यते एवं तर्हि कारी विशेषणम् आकारग्रहणम् अत्र कारी विशेषणम् आकारग्रहणम् न चेत् आकारः कारी भवति अत्र आकारः कारी नास्ति इति कृत्वा अत्र न जायते तदा उच्यते एवमपि अद्याष्टः कदाष्टः अत्राय प्राप्नोति यतोहि अत्र यद्याष्टः एवमेव कदाष्टः अत्र यदाष्टः इत्यत्र किमस्ति अत्र अद्य शब्दात् कदा शब्दात् अत्र अद्य अंच धातोः अंचेः अद्य शब्देन सवर्ण दीर्घः अद्य इति शब्दः अंच इति धातुः तेन अद्याश इति भवति ता प्रत्ययग्रसे अद्याष्टः इति जायते एवमेव कदा पूर्वक अत्र अंच धातुः तेन कदाष्टः इति भवति अत्र किमस्ति अत्र दीर्घात् परः क्ता प्रत्ययः वर्तते उभयत्र अतः अत्र दोषः स्यात् अद्याष्टः कद्याष्टः अशु व्याप्तो इति धातुः वर्तते अद्य शब्द अद्य पूर्वक अशु व्याप्तो अद्य व्याप्नोति इति अद्याष्टः इत्यत्र इत्यपि केचन कथयन्ति अद्य अर्थात् तत्र पाठद्वयं स्वीकृतमस्ति एकः पाठः वर्तते अद्याक्तः इति कदाक्तः इति एतस्मिन् पाठे अद्य शब्दात् अंच धातोः तत्र प्रत्ययतेन अद्याक्तः अद्या तत्र
कदाक्तः इति प्रयोगः वर्तते। यदा च अद्याष्टः कदाष्टः इति वर्तते तदा अद्य पूर्वकात् अत्र अशु व्याप्तौ इति धातोः ता प्रत्यये कृते सति अद्याष्टः कदाष्टः इति रूपं जायते। तो अत्र यः पाठः अत्र वर्तते सः अद्याष्टः कदाष्टः इति वर्तते, तर्हि अत्र न प्राप्नोति। कथं दीर्घात् परः अत्र क्ता प्रत्ययः वर्तते, फलतः अत्र अद्युदात्तता न भवितुमर्हेत्। तदा उच्यते तस्मात् सुष्ठुच्यते निष्ठायां यै दीर्घत्वे प्रतिषेधः न वा बहिरङ्गलक्षणत्वात्। अतः एतत् कथनं सत्यं भवति यत् यै दीर्घत्वे प्रतिषेधः, अर्थात् यै परे यः सुक्च इत्यनेन दीर्घः भवति तस्य प्रतिषेधः वक्तव्यः। तदा उच्यते न वा बहिरङ्गलक्षणत्वात्, अर्थात् बहिरङ्गत्वात् तस्य असिद्धिः स्यात्, अतः कश्चन दोषः भवति। एवं रूपेण साधितं तेन एतस्य तात्पर्यम् एवमेव भवति। निष्ठा तत्र आकारात् परा या निष्ठा तादृशं यत् संज्ञायां विद्यमानं पदं निष्ठान्तं तस्य आद्युदात्ता भवति। एवं रूपेण एतस्य विचारः अत्र सञ्जातः। अदेव अत्र अद्याष्टः इति प्रतीकमादाय कैयटः कथयति एकादेशे कृते आकारः कारी आद्युदात्तत्वं न प्राप्नोति, तस्मात् कारी विशेषपक्षेपि अवश्याश्रयितव्या बहिरंग परिभाषा तस्मात् बहिरंग लक्षणत्वात् इत्येतत् सुष्ठु उच्यते अवश्याश्रयितव्यत्वात् अस्याः परिभाषायाः। ततश्च आद्याक्तः इत्यत्र एकादेशस्य बहिरंगत्वात् सिद्धत्वात् अनात् इति प्रतिषेधः भावः, अर्थात् तत्र न प्रवर्तते। एवं रूपेण अत्र भूयान् विचारः भगवता भाष्यकारेण तद्व्याख्यात्रा कैयटेन उद्योतकारेण च विहितम्। अग्रे तावत् सूत्रं वर्तते आश्रितः कर्ता। आश्रितः कर्ता इति विषये अत्र काशिकाकारः कथयति आश्रित इति शब्दः कर्तृवाची आद्युदात्ता भवति। अत्र अश् धातुः वर्तते अश् भोजने, तो आंग पूर्वकात् अश् धातोः अत्रक्ता प्रत्ययः भवति कर्मणि अर्थे। अत्र अतएव अत्र कर्ता वर्तते, तत्र क्ता प्रत्ययः भवति। कस्मिन् अर्थे वर्तते ता प्रत्ययः, तत्र अत्रक्त प्रत्ययः कर्तरि वर्तते, कर्मणि कर्तरि च क्ता प्रत्ययः। तो अत्र काशिकाकारः भवति आश्रित शब्दः कर्तृवाची आद्युदात्तो भवति। आश्रितः देवदत्तः अश धातोः अयम् आङ् पूर्वात् अविवक्षिते कर्मणि कर्तरि च क्तः भवति, तेन आश्रितः इति रूपं निष्पद्यते। अत्र था थ घ इति स्वरः अत्र प्राप्तः आसीत्, तत्प्रबाध्य अनेन सूत्रेण अत्र आद्युदात्ता भवति। एवं उच्यते अत्र कर्तरि इति यत् कथनं वर्तते, तत्र कर्तरि अर्थे यदा क्ता प्रत्ययः अत्र कर्तरि इति किम् आश्रितम् अन्नम्, अत्र कर्मणि यक्ता प्रत्ययः अत्र न भवति। आश्रितं देवदत्तेन अत्रापि कर्मणि एव वर्तते। पूर्वत्र कर्मणि यक्तः उत्तरत्र भावे, अर्थात् आश्रितम् अन्नम् इत्यत्र तु कर्मणि वर्तते, आश्रितं देवदत्तेन इत्यत्र तु भावे वर्तते। एवं रूपेण काशिकाकारः एतत् सूत्रं व्याख्याति। अत्र भाष्यकारः किं कथयति? भाष्यकारः अत्र पूर्वम् एतदेव कथयति यत् आश्रितः कर्ता, अर्थात् कर्तर्थे अश भक्षणे धातोः अत्र आश्रितः इति निपातनात् तान्तः शब्दः सिद्ध्यति। अत्र आङ् पूर्वक अश धातोः ता प्रत्ययः ईडागमः निपात्यते। किं निपात्यते इत्येव अत्र प्रश्नः जायते। सकर्मकत्वात् अशेः कर्तरि अप्राप्तः अक्तः अत्र निपात्यते, अर्थात् अक्ता विधायकानि यानि सामान्य सूत्राणि सन्ति तैः सूत्रैः अत्र कार्यं कर्तुं न शक्यते। कथं? सकर्मकत्वात्,
यतोहि सकर्मकत्वं वर्तते। तो सकर्मकत्वात् अशेः कर्तरि अपाप्तः यः अक्तः सः अत्य निपातनात् विधीयते। तदा उच्यते भवतु नाम अयं धातुः सकर्मकः। तथापि अत्र कर्मणः अविवक्षा क्रियताम्। यदा कर्मणः अविवक्षा स्यात् तर्हि अविवक्षितकर्मत्वात् अकर्मकत्वव्यवहारः अत्र स्यादेव। यदा अकर्मकत्वव्यवहारः स्यात् तदा कर्तरि अक्तः स भवितुमर्हेत्, न काचन हानिः इति कश्चन वक्तुमर्हति। तदा कथयति पचि ददात्यादीनामपि कर्मविशेषाविवक्षायां कर्तर्यक्तप्रसंगात् एवमपि दृश्यते। यथा पच धातु पचति पचतः पचन्ति यस्य रूपं भवति, एवं दा धातु यस्य ददाति दत्तः ददति इत्यादि रूपं भवति। एतेषामपि धातूनाम् अत्र कर्म विशेषस्य अविवक्षायां कर्तर्यक्ता प्रत्ययस्य स्थितिः दृश्यते। तस्मात् यस्य न कदाचित् एकस्मिन्नेवार्थे द्रव्यधर्मणा संबंधः। एवं अतः अत्र किं करणीयम्? तत्र यस्य न कदाचित् एकस्मिन्नेव अर्थे द्रव्यकर्मणा संबंधः, न कदाचित् एकस्मिन्नेव अर्थे द्रव्यकर्मणा संबंधः, सः अत्र अकर्मकः तत्र गृह्यते, न अन्यः इति कृत्वा अत्र तथा भवति। अग्रे तावत् वार्तिकं भवति आशिते कर्तरिनिपातनम् उपधा दीर्घत्वम् आदिदात्तत्वं च। किं तात्पर्यम् एतस्य वार्तिकस्य? आशितः इति कर्तर्यक्ता प्रत्ययः निपात्यते इति प्रथमः अत्र पदार्थः। आशितः इति कर्तरि निपात्यते, अर्थात् कर्तर्थे आशितः इति निपातनं भवति। एवं अग्रे तावत् उच्यते यतो हि अत्र अग्रे वार्तिककारः कथयति आशिते कर्तरि निपातनम् उपधा दीर्घत्वम् आदिदात्तत्वं च। चेदत्र कर्तरि आश्रितः इत्यस्य प्रत्ययः निपात्यते, तो एवं निपातनम् उपधा दीर्घत्वम् आदिदात्तत्वं च। अर्थात् आश्रितः इति कर्तरि ता प्रत्ययः निपातते, आश्रितवान् आश्रितः, उपधा दीर्घत्वम् आदिदात्तत्वं च निपाते, अर्थात् निपात्रत्रयं भवति। ता प्रत्ययस्य निपातनम्, उपधा दीर्घत्वस्य निपातनम्, आदिदात्तस्य निपातनम्। अग्रे तावत् उच्यते आदिदात्तत्वम् अनिपात्यम्। आदिदात्तस्य निपातनस्य आवश्यकता नास्ति। कथमिति? अधिकारासिद्धम्, अधिकारादेव तत्र स्यात्, भवितुमर्हति। एवं उपधा दीर्घत्वम् अनिपात्यम्, उपधा दीर्घस्यापि निपातनस्य आवश्यकता नास्ति। कथम्? आङ् पूर्वस्य प्रयोग, आङ् पूर्वकस्य प्रयोग स्वयमेव दीर्घः भवति। अत्र पदकारैः न कथनीयं तात्पर्यम्। तो एवं अग्रे तावत् उच्यते आद्युदात्तत्वम् अनिपात्यम्। आद्युदात्तस्य निपातनस्य आवश्यकता नास्ति। कथं तत्र सिद्धः स्यात् आद्युदात्तः? उच्यते अधिकारात् सिद्धं भवति। अनेन सूत्रेण अधिकारात् तत्र सिद्धं स्यात्। उपधा दीर्घत्वम् अनिपात्यम्, यतो हि आङ् पूर्वकः प्रयोगः भवति, स्वयमेव दीर्घः भवति। यद्येवम् अवग्रहः प्राप्नोति, यतो हि यत्र एवं स्थितिर्भवति, यत्र सन्धिकार्यं भवति तत्र अवग्रहः भवति, तर्हि अवग्रहः अत्र प्राप्नोति। तदा उच्यते न लक्षणेन पदकारानुवर्त्यः पदकारिणां लक्षणम् अनुवर्त्यम्। अर्थात् यानि सूत्राणि भवन्ति तानि सूत्राणि व्याकरणशास्त्रस्य पदकाराणां तत्र पदकारान् न अनुसरन्ति। सूत्राणि पदकारान् न अनुसरन्ति, न लक्षणेन पदकारानुवर्त्यः।
तो के अनुसरन्ति पदकाराः एव सूत्राणि अनुसरन्ति अर्थात् सूत्रानुसारं पदपाठं कुर्वन्ति इत्यर्थः। न लक्षणेन अनुवर्त्याः पदकाराणां लक्षणम् अनुवर्तनं यथा लक्षणं पदं कर्तव्यं तदा उच्यते यथा लक्षणं। लक्षणम् अर्थात् यथा तत्र एवं भूतं यल्लक्ष्यं वर्तते तल्लक्ष्यम् अंगीकृत्य अत्र एवं विधेयम् अर्थात् अत्र एवं रूपेण निपातनं करणीयं। यथा लक्षणं पदं कर्तव्यं। यथा लक्षणं यथा सूत्रानुसारेणैव तत्र यद् पदानां तत्र अनुवर्तनं करणीयम् इत्येव अत्र एतस्य सूत्रस्य व्याख्यानं वर्तते। अग्रे तावत् सूत्रं भवति रिक्ते विभाषा। रिक्ते विभाषा इति सूत्रविषये अत्र काशिकाकारः कथयति रिक्तशब्दे विभाषा आदिः उदात्तः भवति। रिक्तशब्दात्र ऋच् धातोः अत्र ता प्रत्ययः तेन रिक्त इति शब्दः भवति। रिक्तशब्देपि आदिः उदात्तः भवति। रिक्तः रिक्तः संज्ञायाम् अत्र निष्ठात् व्यजनात् इत्यनेन पूर्वप्रतिषेधं नित्यम् आद्युदात्तः अत्र प्राप्तः अनेन वैकल्पिकः क्रियते इति एतस्य तात्पर्यं वर्तते। एवमेव येनैव सह एकम् अपरमपि सूत्रं वर्तते विभाषा वेण्विन्धानयोः। विभाषा वेण्विन्धानयोः एतत् सूत्रस्य किं तात्पर्यं? तत् सूत्रं कथयति अत्र किं कथयति तो तर्हि तत् सूत्रस्य विषये उच्यते विभाषा वेण्विन्धानयोः कथयति वेणु इन्धान इत्यनयोः इत्येतयोः विभाषा आदिः उदात्तः भवति। वेणुः वेणुः इन्धानः इन्धानः एतेषाम् आदिः उदात्तः भवति। वेणुशब्दोऽयम् अजिव्रीरिभ्यो नित् इति णु प्रत्ययान्तः नित्यत्वात् आद्युदात्तः। एवमेव अत्र किम् उच्यते वेणुः वेणुः इन्धानः इन्धानः एते विकल्पेन अत्र आद्युदात्तः भवति। पक्षे तत्र अन्तोदात्तः भवन्ति इत्यर्थः। अत्र उच्यते वेणुशब्दः अत्र कीदृशः वर्तते? उच्यते वृजिव्रीरिभ्यो निति इति सूत्रेण अत्र वेणुशब्दः वी धातोः अज धातोः अत्र भवति। अजेर्वी इत्यत्र वी इत्यादेशः भवति। णु प्रत्ययश्च णु प्रत्ययान्तः नित्यत्वात् नित्यम् आद्युदात्तः अत्र वेणुशब्दः वर्तते। इन्धानशब्दोऽपि यदा चानशन्तः तदा चित्वात् अन्तोदात्तः भवति। किन्तु यदा सः अत्र शानच् प्रत्ययान्तः भवति तदा लसार्वधातुकानुदात्तत्वे कृते उदात्तवृत्तिस्वरेण मध्योदात्तः भवति। तदेवम् अविन्धाने सर्वथा सुखमं तत्र उच्यते। एतस्मिन् विषये काशिकाकारः कथयति उदात्तनिवृत्तिस्वरेण मध्योदात्तः भवति। अपि च तदेवम् इन्धाने सर्वथा अप्राप्तम् आद्युदात्तत्वं पक्षे विधीयते। तत्र आद्युदात्तः भवति पक्षे तत्र अन्तोदात्तः भवति। वेणुर्व वीण इत्युपमानं यदा संज्ञा भवति तदा संज्ञायाम् उपमानम् इति सूत्रे नित्यत्वात् आद्युदात्तम् इष्यते। अनेन वैकल्पिकविधानं क्रियते। तो एवं रूपेण विभाषा वेण्विन्धानयोः इति सूत्रस्य तात्पर्यम् अत्र कथितम्। अत्र अनयोः सूत्रयोः विषये अत्र भाष्यकारः सहैव स्वीयं व्याख्यानं वदति। किमियं प्राप्ते विभाषा आहोषित अप्राप्तो। यतो विभाषा शब्दः सूत्रद्वये उक्तः। रिक्ते विभाषा इत्यत्रापि विभाषा शब्दः उक्तः वर्तते। विभाषा वेण्विन्धानयोः अत्रापि विभाषा शब्दः वर्तते। तर्हि विभाषा विषये चिन्तनं न वेद विभाषा इति सूत्रे कृतं वर्तते भाष्ये। तत्र प्रश्नः उत्थापितः कति विभाषा? प्राप्त विभाषा, अप्राप्त विभाषा, प्राप्ता प्राप्ति भाषा।
तर्हि रिक्ते विभाषा विभाषा वेणिन्धानयोः इत्यत्र कीदृशी विभाषा वर्तते? प्राप्त विभाषा, अप्राप्त विभाषा, प्राप्त विभाषा। तत्र एतेषु तावत् अत्र यः विभाषा शब्दः प्रयुक्तः वर्तते सः कीदृशः? प्राप्त विभाषा रूपः वर्तते, अप्राप्त विभाषा रूपः वर्तते, अथवा प्राप्ताप्राप्त विभाषा रूपः वर्तते इति प्रश्नः जायते। अतएव प्रश्नः भवति किमियं प्राप्ते विभाषा आहुषित अप्राप्ते, कथं च प्राप्ते कथं च अग्रते। तो एवं अथवा प्राप्ताप्राप्त विभाषा इति विभाषात्रयस्य वैकल्पिकस्य सत्त्वात् कस्मिन् अर्थे अत्र विभाषापदं वर्तते इति प्रश्नः जायते। अत्र अत्र भाष्यकारः कथयति किमियं विभाषा प्राप्ते विभाषा आहुषित प्राप्ते कथं च प्राप्ते कथं च अप्राप्ते उच्यते यदि संज्ञामानं निष्ठात् व्यजनात् इति वा नित्ये प्राप्ते आरम्भः तदा प्राप्ते अन्यथा अप्राप्ते। अर्थात उभयोः स्थितिः वर्तते, प्राप्त विभाषा अपि स्थितिः वर्तते, अप्राप्त विभाषा अपि वर्तते। यथा वेणुरुक्तयोः अप्राप्ते विभाषा, अत्र अप्राप्ते विभाषा वर्तते। एवं अत्र उच्यते कथं च प्राप्ते कथं च अप्राप्ते यदि संज्ञामानं निष्ठात् व्यजनात् इति वा नित्ये प्राप्ते आरम्भः तदा प्राप्ते विभाषा अन्यथा तु अप्राप्ते इत्युक्तम्। अर्थात एतैः सूत्रैः चेत् विभाषा प्राप्ति भवति तदा अत्र अप्राप्त विभाषा इत्युच्यते, अन्यथा प्राप्त विभाषा वक्तुं शक्यते। तो वेणुरिक्तयोरभावे विभाषा एवं प्राप्ते नित्यः विधिः वेणुर्वेणुः गोरुक्तः इव गोपाल एवं रूपेण अद रिक्तः नाम कश्चित्, क्षम्यताम्, रिक्तः नाम कश्चित्, वेणुः रिक्तः नाम कश्चित् इति धिया अत्र स्थितिर्भवति। तात्पर्यं किमस्ति? अत्र संज्ञायां पूर्वप्रतिषेधात् अत्र नित्यः विधिः प्रवर्तते वेणुरुक्ति विषये इति तात्पर्यम् एतस्य जायते। तो वेणुरुक्तयोः प्राप्ते विभाषा, यतो हि केनापि प्राप्तः न स्यात् तस्य अत्र विभाषा अर्थात् वैकल्पिक प्राप्ति विधानमेव। प्राप्ते नित्यो विधि, प्राप्ते नित्या विधि वद वेणुः रिक्तो नाम कश्चित् एवं उच्यते। अग्रे तावत् तत्र सूत्रं वर्तते उपोत्तमं रीति। उपोत्तमं रीति इति सूत्र विषये अत्र काशिकाकारः वदति हृदन्तस्य उपोत्तमम् उदात्तं भवति। अर्थात ऋकारः यस्य अन्ते भवति एवं भूतायः प्रत्ययः हृदन्त अर्थात रकारित संज्ञक प्रत्ययान्तस्य उपोत्तमम् उदात्तं भवति। उपोत्तमं नाम अन्त्य समीपम्, उत्तमम् अन्त्यं तस्य समीपम् उपोत्तमम्। तत्र त्रिप्रभृत्यानाम् अन्त्यम् उदात्तम् अर्थात हृदन्तस्य अत्र उपोत्तमम् उदात्तं भवति। अर्थ हृदन्तस्य अर्थात तत्र रकारेत् संज्ञकस्य तो त्रिप्रभृतीनाम् अन्त्यम् उत्तमम् तस्य समीपे यद् उत्तमम् उपोत्तमम् तत् आत्मदात्तं भवति। यथा करणीयम् अतः क्री धातोः अनियर प्रत्ययः, अनियर प्रत्ययः ऋत वर्तते। एवं हरणीयम् अत्रापि तथैव भवति। पटुजातीयः अत्र जातीयर प्रत्ययः सोऽपि ऋदन्तः भवति। एवं मृदुजातीयः अत्रापि जातीयर प्रत्ययः। तो अत्र प्रत्ययस्वरं प्रबाध्य अनेन आद्युदात्तता विधीयते, किन्तु यत्र प्रत्ययः तत्र तथा वर्तते तद्रूपेण तो प्रत्ययस्वरः एव भवति, तत्र भिन्नः स्वरः न भवति इति अनेन एतस्य विषये व्याख्यानम् अत्र कृतं वर्तते। भाष्ये तावत् एतस्मिन् सूत्रे किमपि अधिकं कथनं नास्ति, केवलं सामान्येन कथनं वर्तते
यत् उपोत्तम ग्रहणं किमर्थं न रीति पूर्वम इत्येव चेष्य रीति पूर्वम इत्यनेनैव स्यात् अर्थात रीति प्रत्यांत रीति प्रत्यय रकारी संज्ञ का प्रत्यय ततः पूर्वम यद वर्तते स उदात्तः वर्तते तेन अत्र तदर्थम अत्र रीति इति ग्रहणम अत्र उपोत्तम ग्रहणम कृते वर्तते नरि इति पूर्वम इत्येव उच्यते अग्रे तावत् एतद्विषये तत्र भाष्यकारः कथयति मतोः पूर्वम् आत् संज्ञायां स्त्रियाम् इत्यत्र पूर्वग्रहणं न कर्तव्यं भवति मतोः पूर्वमात् संज्ञायां स्त्रियाम् इत्यत्र पूर्वग्रहणस्य आवश्यकता न भवति पूर्वग्रहणं न कर्तव्यं भवति एवं तर्हि उपोत्तम ग्रहणम् उत्तरार्थं बोध्यम् अर्थात् उत्तरार्थम् एतस्य स्वरूपं वर्तते चङ्ग्यन्यतरस्याम् उपोत्तमम् इत्येवम् अत्र करणीयम् इह मा भूत् मा हि स्म दधत् अत्र न भवेत् इत्यपि चिन्तनीयं वर्तते एवं रीत्या एतस्य सूत्रस्य विचारः अत्र भगवता भाष्यकारेण विहितः अग्रे तावत् सूत्रद्वयं वर्तते प्रथमं सूत्रम् अस्ति अन्तोवत्याः द्वितीयं सूत्रं वर्तते ईवत्याः यद्यपि भाष्यकारेण इति सूत्रद्वयं सहैव व्याख्यातं किन्तु अत्र काशिका ग्रंथे सर्वाणि सूत्राणि पृथक् पृथक् एव अत्र कथितानि सन्ति तेषां तथा विचारः वर्तते यथा अन्तोवत्याः इत्यस्य प्रवृत्ति संज्ञा विषये भवति संज्ञायाम् इत्येव इति काशिकाकारः वदति अवति शब्दान्तस्य संज्ञायाम् अन्तः उदात्तः भवति इति सूत्रतात्पर्यं यथा अजिरवती खदिरवती हंसवती कारण्डवती इत्यत्र अत्र अग्रे किं करणीयम् इत्यद्विषये उच्यते यत् संज्ञायाम् अन्तः अवति शब्दान्तस्य भवति इति अन्यत्र न भवति यथा अजिरवती खदिरवती हंसवती कारण्यवती अत्र गि प्रत्ययान्त एते शब्दाः वर्तन्ते तो एवम् अत्र यथा अजिरवती अजिरः अस्ति यस्याः सा अजिरवती खदिरः अस्ति अस्याः सा खदिरवती हंसः अस्ति अस्याः इति हंसवती कारण्डम् अस्ति अस्याः इति कारण्डवती एवं रूपेण अत्र सर्वत्र तत्र मतु प्रत्ययः अनन्तरम् अत्र गीपादि कृते सति एते शब्दाः सिद्ध्यन्ति अजिरवती खदिरवती एवं अग्रे तावत् उच्यते काशिकाकारेण अवत्या इति किमुच्यते न वत्या इत्येव उच्यताम् अवत्या इत्यस्य स्थाने केवलं वत्या इत्येव उच्यताम् तदापि तत्र कार्यसिद्धिः स्यात् तदा उच्यते नैवं शक्यम् अत्र एवं न वक्तुं शक्यते कथं तत्र अत्र एवं स्वीकारे एतद्विषये अत्र अतिव्याप्तिः भवति यथा राजवती अत्र राजवती इति यद् अत्र वतु प्रत्ययः वर्तते राजवती इत्यत्र न तु मतु प्रत्ययः वर्तते अतः अत्र वती इति स्वरूपम् एतस्य न स्यात् अतः एवम् उच्यते राजवती स्वरविधौ न लोपस्य असिद्धत्वात् नायं भवति इति शब्दः नायम् अवति इति शब्दः यतो हि अत्र राजन्वती इति भवति लो नकारस्य लोपे स्थितिः राजवती अदृश्यतया नकार लोपः न भवति असिद्धत्वात् नकार लोपः सिद्ध यदा भवति तदा राजन्वती इति स्यात् तर्हि अवती इति स्वरूपं न तिष्ठेत् अतः तदर्थम् अत्र करणीयं वत्वं पुनराशया सिद्धं भवति इत्येवम् अत्र उक्तम् एवमेव अपरं सूत्रं वर्तते ईवत्याः ईवत्याः इति सूत्रविषये अत्र काशिकाकारः भवति इवती शब्दान्तस्य अन्तः उदात्तः भवति अर्थात् इवती इति शब्दः यस्मिन् समुदाये वर्तते अन्ते तस्य अन्तः उदात्तः भवति स्त्रियां संज्ञायां च विषये यथा अहोवती अहीवती कृषिवती मुनिवती अत्र इवती शब्दः वर्तते अतः तस्य अन्तः उदात्तः जायते
एतद्विषये अयं तावत् भाष्यकारः कथयति यत् प्रश्नः एव तस्य तादृशं किमर्थम् इदम् उभयम् उच्यते अत्र तत्र अवत्याः इति ईवत्याः इति केवलं वत्याः इत्येव उच्येत तदा उच्यते वत्या इत्युच्यमाने राजवती अत्रापि प्रसज्येत यतोहि अत्रापि वती इति वर्तते अथ अवत्याः इत्युच्यमाने कस्मादेव न भवति असिद्धो नलोपः सिद्धः भवति तस्य असिद्धत्वात् नैषः अवति इति शब्दः भवति कस्तर्हि भवति अन्वति इति शब्दः भवति अतः अत्र दोषः न जायते यथैव तर्हि अलोपस्य सिद्धत्वात् नावति शब्दः एवं वत्वस्य असिद्धत्वात् नावति शब्दः उभयस्य तत्र तुल्यता वर्तते अतः आश्रया सिद्धत्वं तस्य यदाश्रयं तस्य स्वरूपं वर्तते तेन रूपेण तस्यापि साधुत्वं भवितुमर्हति एवं रूपेण अत्र भाष्यकारः एतेषां सूत्राणां व्याख्यानं कृतवान् अग्रे तावत् पुनः एतस्मिन् विषये वयं श्वः विचारं कर्ता स्मः अद्य अत्र विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।